चतुस्सप्ततितमः सर्गः कैकेय्याक्रोशः ताम तथा गर्हयित्वा तु मातरं भरतस्तदा रोषेण महताविष्टः पुनरेवाब्रवीद्वचः राज्याद् भ्रंशस्व कैकेयी नृशंसे दुष्टचारिणी परित्यक्ता च धर्मेण मामृतं रुदति भव किं नु ते दूषयद्राजा रामो वा भृशधार्मिकः ययोर्मृत्युर्विवासश्च त्वत्कृते तुल्यमागतौ भ्रूणहत्यामसि प्राप्ता कुलस्यास्य विनाशनात् कैकेयी नरकं गच्छ मा च भर्तु सलोकताम् यत्त्वया हीदृशं पापं कृतं घोरेण कर्मणा सर्वलोकप्रियं हित्वा ममाप्यापादितं भयं त्वत्कृते मे पिता वृत्तः रामश्चारण्यमाश्रितः अयशो जीवलोके च त्वयाहं प्रतिपादितः मातृरूपे ममामित्रे नृशंसे राज्यकामुके न तेहमभिभाष्योऽस्मि दुर्वृत्ते पतिघातिनी कौसल्या च सुमित्रा च याश्चान्या मम मातरः दुःखेन महताविष्टाः त्वां प्राप्य कुलदूषणीं न त्वमश्वपते कन्या धर्मराजस्य धीमतः राक्षसी तत्र जातासि कुलप्रध्वंसिनी पितुः यत्त्वया धार्मिको रामः नित्यं सत्यपरायणः वनं प्रस्थापितो दुःखात् पिता च त्रिदिवं गतः यत्प्रधानासि तत्पापं मयि पित्रा विना कृते भ्रातृभ्यां च परित्यक्ते सर्वलोकस्य चाप्रिये कौसल्यां धर्मसंयुक्तां वियुक्तां पापनिश्चये कृत्वाकं प्राप्स्यसे त्वद्य लोकं निरयगामिनी किं नावबुध्यसे क्रूरे नियतं बन्धुसंश्रया ज्येष्ठं पितृसमं रामं कौसल्यातनुसंभवम् अङ्गप्रत्यङ्गज पुत्रः हृदयाच्चापि जायते तस्मात् प्रियतमो मातुः प्रिया एव तु बान्धवाः अन्यदा किल धर्मज्ञाः सुरभिः सुरसम्मता वहमानौ ददर्शोर्व्यां पुत्रौ विगतचेतसौ तावर्धदिवसे श्रान्तौ दृष्ट्वा पुत्रौ महीतले रुरोद पुत्रशोकेन बाष्पपर्याकुलेक्षणा अधस्ताद् व्रजतस्तस्याः सुरराज्ञो महात्मनः बिन्दव पतिता गात्रे सूक्ष्मासुरभिगन्धिनः इन्द्रोऽप्यश्रुनिपातं तं स्वगात्रे पुण्यगन्धिनं सुरभिं मन्यते दृष्ट्वा भूयसीं तां सुरेश्वरः निरीक्षमाणशक्रस्तां ददर्श सुरभिं स्थिताम् आकाशे विष्टितां दीनां रुदन्तीं भृशदुःखितां तां दृष्ट्वा शोकसन्तप्तां वज्रपाणिर्यशस्विनीम् इन्द्रप्राञ्जलिरुद्विग्नः सुरराजो ब्रवीद्वचः भयं कच्चिन्न चास्मासु कुतश्चिद्विद्यते महत् कुतो निमित्तशोकस्ते ब्रूहि सर्वहितैषिणी एवमुक्ता तु सुरभिः सुरराजेन धीमता प्रत्युवाच ततो धीरा वाक्यं वाक्यविशारदा शान्तं पापं न वक्किञ्चित् कुतश्चिदमराधिप अहं तु मग्नौ शोचामि स्वपुत्रौ विषमे स्थितौ एतौ दृष्ट्वा
वृषौ दीनौ सूर्यरश्मि प्रतापितौ अर्ध्यमानौ बलिवर्धौ कर्षकेण सुराधिप मम कायात् प्रसूतौ हि दुःखितौ भारपीडितौ यौ दृष्ट्वा परितव्येऽहं नास्ति पुत्र समप्रियः यस्या पुत्र सहस्रैस्तु कृत्स्नं व्याप्तमिदं जगत् ताम् दृष्ट्वा रुदतीं शक्रः न सुतान् मन्यते परम् सदा प्रतिमवृत्तायाः लोकधारणकाम्यया श्रीमत्या गुणनित्यायाः स्वभावपरिचेष्टया यस्या पुत्र सहस्राणि सापि शोचति कामदुक् किं पुनर्या विना रामं कौसल्या वर्तयिष्यति एकपुत्रा च साध्वी च विवत्सेयं त्वया कृता तस्मात् त्वं सततं दुःखं प्रेत्य चेह च लप्स्यसे अहं ह्यपचितिं भ्रातुः पितुश्च सकलामिमां वर्धनं यशसश्चापि करिष्यामि न संशयः आनाय च महाबाहुं कौसल्याय महाबलं स्वयमेव प्रवेक्ष्यामि वनं मुनिनिषेवितं न ह्यहं पापसंकल्पे पापे पापं त्वया कृतं शक्तो धारयितुं पौरैः अश्रुकण्ठैर्निरीक्षितः सा त्वमग्निं प्रविश वा स्वयं वा दण्डकान्विष रज्जुं बधान वा कण्ठे न हि तेऽन्यत्परायणम् अहमप्यवनिं प्राप्ते रामे सत्यपराक्रमे कृतकृत्यो भविष्यामि विप्रवासितकल्मषः इति नाग इवारण्ये तोमराङ्कुशचोदितः पपात भुवि संक्रुद्धः निःश्वसन्निव पन्नगः संरक्तनेत्र शिथिलाम्बरस्तथा विधूत सर्वाभरण परन्तपः बभूव भूमौ पतितो नृपात्मजः शचीपते केतुरिवोत्सवक्षये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे कैकेय्याक्रोशो नाम चतुःसप्ततितमः सर्गः।